शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेते सर्वविघ्नोपशान्तये। ॐ भूः ॐ भवः ॐ शुभः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ आपः ज्योतिरवः अमृतं ब्रह्म भोर्भवस्सु वरो। नमो पार्थ समस्त दुर्दक्षय द्वारा श्री परमेश्वर प्रीत्यर्थम श्रौतस्मार्त विधि विहित नित्यकर्म अनुष्ठान सदाचार योग्यता सिद्ध्यर्थम ब्रह्म तेजसः अभिवृद्ध्यर्थम यज्ञोपवीत धारणं करिष्ये। जलं जपित्वापोपस्पृश्य यज्ञोपवीत धारण महामन्त्रस्य परब्रह्म ऋषिः अनुष्टुप्छन्दः परमात्मा देवता यज्ञोपवीत धारणे विनियोगः। यज्ञोपवीतं परमं पवित्रं प्रजापते यत्सगजं पुरस्तात् आयुष्यम् अग्रियं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं फलमस्तु तेजः। ॐ यज्ञोपवीतं परमं पवित्रं प्रजापते यत्सगजं पुरस्तात् आयुष्यम् अग्रियं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं फलमस्तु तेजः। यज्ञोपवीतं परमं पवित्रं प्रजापते यत्सगजं पुरस्तात् आयुष्यम् अग्रियं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं फलमस्तु तेजः। अशम्भुविष्णुपाय नमः अनन्ताय नमः गोविन्दाय नमः। तं भिन्नदन्तुं जीर्णं कश्मल दूषितं विसृजामि जले ब्रह्म वर्चः दीर्घायुः अस्तु मे। अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः। ॐ प्रातरग्निं प्रातरिन्द्रकं हवामहे प्रातर्मित्रावरुणा प्रातरश्विना दुरजेद्राजादित्यं प्रां भक्षेत्याः महाप्रणे दर्भगणस्य राजोपहेमान्द्रियमुदवदन्नः महाप्रणोदर्यगोभिरश्वे ब्रह्मणवेन् प्रबन्धस्याम उदेदानीं भगवन्तस्याम उदप्रविद्धमुदमध्ये अन्नः उदोदिदामगमन् सूर्यश्च भयं देवानागं सुमदोऽस्य कृतन्दुहाना विश्वतप्रवीणा योऽयं भावदुष्टविष्टदानः योमाग्ने भागिरकं दन्तमथाभागं जगीर्षते अभागवन्नेदमुदरमावन्ने भागिनं गुरु भाग्यदेवतायै नमः। ध्रुवन्धे राजावरुणो ध्रुवन्धे वो बृहस्पतिः ध्रुवन्ध इन्द्रजाग्निश्चराक्रं धारयतां ध्रुवां देवीं वाजमजनयन्त देवाः तां विश्वरूपा पशवममङ्ग तां विश्वरूपा पशवो वदन्ति वित्रन्दे दुर्धेम्नोऽस्तु अनुराधानविषावर्धयन्तः सधञ्जीवेव शरदशवीराः दीर्घायुष्यमस्तु। शुक्लां भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ॐ भूः ॐ भवः ॐ शुभः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ आपः ज्योतिरसः अमृतं ब्रह्म भोर्भवस्सु वरो। नमो पार्थ समस्त दुर्दक्षयद्वारा श्री परमेश्वर प्रीत्यर्थं तदेव लग्नं सुदिनं तदेव ताराफलं चन्द्रफलं तदेव विद्याफलं दैवफलं तदेव लक्ष्मीपतेः अङ्गुलीयकं स्मरामि। करिष्यमाणस्य कर्मणः निर्विघ्नेन परिसमाप्त्यर्थम् आदौ महागणपति पूजां करिष्ये। आदौ महागणपति पूजां करिष्ये। भूतिभिः शीतसाधनं भोक्तवस्तुरो अस्मिन्ने हरिद्राबिम्बे सुमुखं
महागणपतिं ध्यायामि महागणपतिं आवाहयामि महागणपतये नमो नमः आसनं समर्पयामि महागणपते नमः आद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि स्नानं समर्पयामि स्नानानन्तरमिदम् आचमनीयं समर्पयामि महागणपतये नमो नमः वस्त्रार्थम् उपवीतार्थम् आभरणार्थम् अक्षतानि समर्पयामि महागणपतये नमो नमः दिव्यपरिमल गन्धान् धारयामि गन्धस्योपरि हरिद्रा कुङ्कुमं समर्पयामि तदुपरि अक्षतानि समर्पयामि पुष्पाणि समर्पयामि पुष्पैः पूजयामि सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णकाय नमः लम्बोदराय नमः विकटाय नमः विघ्नराजाय नमः विनायकाय नमः धूमकेतवे नमः गणाध्यक्षाय नमः भालचन्द्राय नमः गजाननाय नमः वक्रतुण्डाय नमः शूर्पकर्णाय नमः हेरम्भाय नमः स्कन्दपूर्वजाय नमः सिद्धिविनायक स्वामिने नमः महागणपतये नमो नमः धूपदीपार्थम् अक्षतानि समर्पयामि भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् सत्यन्वर्तेन परिषिञ्जामि अमृतोपस्तरणमसि महागणपतये नमो नमः प्राणाय स्वाहा अपानाय स्वाहा ज्ञानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा महागणपतये नमो नमः अतनीफलं महानैवेद्यं निवेदयामि तीर्थमृताभिधानमसि आचमनीयं समर्पयामि ऊकीफल समायुक्तं नागवल्ली गणेद्युतं कर्पूर चूर्ण संयुक्तं ताम्बूलं प्रतिगृह्यतां महागणपतये नमो नमः कर्पूर ताम्बूलं समर्पयामि शिवशुधाय श्रीवरदमूर्तये नमो नमः महागणपतये नमः आनन्द कर्पूर नीराजनं सन्दर्शयामि आचमनीयं समर्पयामि इन्द्रद्रुमेण पञ्चदशेन मध्यमितं वातेन सहरेण रक्षां धारयामि योपां पुष्पं वेद पुष्पवान् प्रजावाहं भगवान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावाहं भगवान् भवति महागणपतये नमो नमः वेदोक्त मन्त्रपुष्पाञ्जलिं समर्पयामि मन्त्रपुष्पं समर्पयामि सुवर्णपुष्पं समर्पयामि नमोपचाराणि समर्पयामि महाकाय यतोहि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा यः शिवः नाम रूपाद्य या देवी सर्वमङ्गलयोः संस्मरणात् पुंसां सर्वतः जयमङ्गलं विघ्नेश्वर महाराज सर्वदेव नमस्कृत मया आरभ्यम् इदं कर्म निर्विघ्नं कुरु सर्वदा शकाननं कुङ्कुमरत्न वर्णं महामतिं दिव्य मयूर वाहनं रुद्रस्य सनो सुरसैन्यनादं हंसदागं शरणं प्रपद्ये षण्मुखाय विद्महे महासेनाय धीमहि तन्नः प्रचोदयात् श्रुतिस्मृति पुराणानाम् आलयं करुणालयं नमामि भगवत्पाद शङ्करं लोकशङ्करं तथा शिवसमारम्भा शङ्कराचार्य मध्यमा भगवते आचार्य पर्यन्तां मध्ये गुरुपरम्परा कल्याणानन्द गात्राय स्वामिनाथप्रदायिने श्रीमते वेङ्कटनाथाय श्रीनिवासाय मङ्गलं
लोकनाथ सदानंद सर्वलोक दयावर रक्ष रक्ष महाभागो शास्त्रे सिद्धं नमो नमः अपार करुणा सिंधु ज्ञानदं शांतरूपिणं श्री चंद्रशेखर गुरुं प्रणमामि मुदाम्यहं महागणपतये नमो नमः अभीष्ट प्रार्थनानि समर्पयामि अनया पूजया महागणपति प्रीयताम् भरदं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ॐ भूर्भुवः ॐ भवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओमापः ज्योतिरसः अमृतं ब्रह्म भूर्भुवस्सुवरों नमोपात्त नमस्त दुरितक्षयद्वारा श्री परमेश्वर प्रीत्यर्थं शुभाभ्यां शुभे शोभने मुहूर्ते आद्य ब्रह्मणः द्वितीयपरार्धे श्रीहरेः श्वेतवराह कल्पे वैवस्वत मन्वन्तरे अष्टाविंशति तमे कलियुगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणे पार्श्वे सकाब्दे अस्मिन् वर्तमाने व्यावहारिके प्रभवादीनां षष्ट्याः संवत्सराणां मध्ये विश्वावसु नाम संवत्सरे दक्षिणायने शरदृतौ कार्तीकमासे मध्ये शुक्लपक्षे पञ्चम्यां शुभतिथौ वासरः वासरस्तु होमवासरयुक्तायां उत्तिराषाढ नक्षत्र युक्तायां शुभनक्षत्र शुभयोग शुभकरण एवं गुण विशेषेण विशिष्टायाम् अस्यां वर्तमानायां पञ्चम्यां शुभतिथौ परमेश्वर प्रीत्यर्थम् अस्माकं सह कुटुम्बानां क्षेमस्थैर्य धैर्य वीर्य विजय आयुः आरोग्य ऐश्वर्याणाम् अभिवृद्ध्यर्थं धर्मार्थ काममोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थम इष्टकाम्यार्थ सिद्ध्यर्थम वल्लभ महागणपति प्रसाद सिद्ध्यर्थम आयुर्देवता अष्टाविंशति नक्षत्र देवता प्रसाद सिद्ध्यर्थम मम इष्टदेवता कुलदेवता ग्रामदेवता प्रसाद सिद्ध्यर्थम विशेषतः गर्गगोत्र उद्भवस्य अभवरणि नक्षत्रे मेषराशौ जातस्य शर्मणः अस्य मम रोहिणी नक्षत्रे वृषभराशौ जातायाः नाम्याः अस्याः मम धर्मपत्न्याः अभवरणि नक्षत्रे मेषराशौ जातस्य शर्मणः अस्य कुमारस्य मम कुमारस्य प्रसूतिकागृह सिद्ध्यर्थं सुद्ध्यर्थ स्वस्ति पुण्याः वाचन जातकर्म नामकरण कर्मणा संस्करिष्यामि जातकर्म नामकरण कर्मणा संस्करिष्यामि स्थलशुद्ध्यर्थं मण्डप शुद्ध्यर्थम आत्म शुद्ध्यर्थम शरीर शुद्ध्यर्थम गृह शुद्ध्यर्थम शुद्ध्यर्थ स्वस्ति पुण्याः आचनं करिष्ये तदर्थं गृहप्रीति दानञ्च करिष्ये।
महागणपतये नमो नमः नमस्ते उपचाराणि समर्पयामि अगजानन पद्मासनं व्यासनम् आत्मीयम् अनेकदन्तम् उत्थानम् एकदन्तं उपासने ओ भवस्तु वरो अस्मात् हरिद्रा सिंहात् सुमुखं महागणपतिं यथा सुखं यथा स्थानं प्रतिष्ठापयामि शुभादे क्षेमाय पुनः आगमनाय च चतुरस्य राजा वर्णोऽपि राजः नक्षत्राणां भवति गजज्येष्ठः नो देवेभ्यः प्रणतो दीर्घमायुः महागणपतिप्रसादेन सर्वाभीष्टफलसिद्धिः सदस्येनोहदस्यविवः नाकेषु पर्णमभयप्रदं दङ्ग्रदावेनन्दोऽभ्यदत्वा हिरण्यपक्षमरुणसुदोदयमदयोनो नमोऽस्तु इदं विष्णुर्विचक्रमे देधानदेवतं नमोढमध्यवागुंसुरे इन्द्रं विश्वाविविधान्तमदरदङ्गिरः तथीदमतं रथीनां वाजानं सप्पतिं पदिम् आपो वायुं सर्वविश्वाभूतान्याव प्राणावाव पर्वतापोर्णमावो मृतवाव सम्प्राणावो विराडावज्वराडावचन्दागत्याभो ज्योतिगतवा सर्वा देवताः भवस्तु वरावो ओम् अवप्रणयते श्रद्धावावः श्रद्धामेवारभ्यप्रणयते प्रणयते यज्ञो वावः यज्ञमेवारभ्यप्रणयते प्रणयते वज्रो वावः वज्रमेव भद्रामो वीरक्षोऽग्निः रक्षतावः प्रणयते मोवे देवानां वेदधाम देवानां मोवे सर्वा देवताः देवता एवारभ्यप्रणयते मोवे शान्ताः संभागं चित्रभीमेः कूर्चा धीराक्षदाङ्गोरा सिन्धिकर्मवदातनः तमप्रियापदं सुरकर्मणे च भूतादाघाय मल्लवतजायत्मान् सुभेदर्पेण धर्मदोषामनस्तये नालकिरदुर्णे तारदं पदागवापं पीठाजमेण तादर्वेदमुद्रादरदतीर्थापदाम्बराः आयान्तु यजमानताः कुटुम्बसमेतोत्तुन्दुरदक्षेकारकाः इमं मे वरुणश्रुतिः मध्यात्मनया अमुत्राजये तत्त्वायामि ब्रह्मणा वन्दमाशुदादारस्ते यजमानो हविर्भिः अहेयमानो वरुणेः भोदुर्वाणाय प्रमोषेः भोद्भोस्तुरोऽस्मिन् कुम्भे सकलतीर्थाधिपतिं वरुणं ध्यायामि वरुणम् आवाहयामि ॐ भूः वरुणं ध्यायामि ॐ भुवः वरुणं ध्यायामि ॐ सुवः वरुणं ध्यायामि ॐ भोद्भोस्तुभः वरुणं ध्यायामि वरुणम् आवाहयामि आयुष्टे विश्वधोद्वन्निर्वरेण्यः वनते प्रणतप्रहैचमुर्वाणिदे आयुर्धान्ये अविशोजिषानकृतप्रतीको हृदयोनरेति हृतं पीत्वा मधुजारिकव्यं विदेव पुत्रम् अभिरक्षतादिवम् आयुर्देवतां ध्यायामि आवाहयामि गणानां त्वा गणपतिं नमामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शरणोदभिश्रीदसादनम् ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् भोद्भोस्तुरोऽस्मिन् कुम्भे वल्लभाम्बासमेत महागणपतिं ध्यायामि आवाहयामि अपपात्मानं प्रणेस्मरन्तो दध्यवो राजा भगवान् विचट्टां लोकस्य राजा महतो महानिः सुवर्णपन्थामपेङ्गणोदयो यस्मिन् नक्षत्रे मे राजाः यस्मिन्नेन प्रपिठञ्चन्त देवाः तदशत्रुहविषायजाम अपपात्मानं प्रणेस्मरन्तो अपवर्णी नक्षत्रदेवता यमं ध्यायामि आवाहयामि सर्वाभ्यो देवताभ्यो नमः आसनं समर्पयामि पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि स्नानं समर्पयामि स्नानानन्तरमिदम् आचमनीयं समर्पयामि वस्त्रार्थं शुभवीदार्थम् आभरणार्थं रक्षतां समर्पयामि दिव्यपरिमल गन्धां धारयामि गन्धस्योपरि हरिद्राकुङ्कुमं समर्पयामि तदुपरि रक्षतानि समर्पयामि पुष्पमालां समर्पयामि पुष्पैः पूजयामि ॐ वरुणाय नमः प्रचेतसे नमः रूपिणे नमः अपापतये नमः मकरवाहनाय नमः वासहस्ताय नमः तीर्थराजाय नमः जलाधिपतये नमः पश्चिमाधिपतये नमः समुद्रराजाय नमः वरुणाय नमः केशवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः रविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः शङ्करशराय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अधोक्षजाय नमः अच्युताय
शुद्धिकर्मणः आत्म गृह स्थल शरीर भूभाण्डा शुद्धिकर्मणः पुण्या भवन्तो पुण्याः कर्मणोऽस्तु सर्वोपकरण शुद्धिकर्मणे आत्मशुद्धिकर्मणे गृहस्थल शुद्धिकर्मणे पशूनिकाग्रह शुद्धिकर्मणे सिद्धिं भवन्तो कर्मरज्यता सिद्धिः समृद्धिः पुण्याः समृद्धिः शुभं कर्मणस्तु प्रजापति प्रियता भगवान् प्रजापतिः शांतिरस्तु पुष्टिरस्तु पुष्टिरस्तु अग्निवृद्धिरस्तु अविघ्नमस्तु आयुष्यमस्तु आरोग्यमस्तु धनधान्यसमृद्धिरस्तु एतान्यामयसेवे हरिष्ठनिरतमस्तु आग्नेयां यत्पापं तत्प्रतिहतमस्तु सर्वाः सम्मतः सन्तु सर्वशोभनम् अस्तु ओम शांति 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 हिरण्यग्राविणं विष्णुरस्तजवाजनः सुरभीनो अमुकाप्राणुनानृतया भविष्ठामयो भवस्तान ऊर्जेधादना महेरणा दक्षिणे योगशिवत मोरदस्य भायदेहनः शरीरमादरः तस्मा अरङ्गदक्षय जन्मदा आपो जनैराजनः यज्ञवर्णाशपुरोयासुतः अग्नेयागतं ददेवोपासः सन्तुर्जोनामबन्धो या साङ्गा जामनोयामृत्यहत्यामृत्यञ्जनानां तस्योयाक्तावकानबन्धो या सानं देवादिव्यमृतरक्षया अन्तरङ्गेवकदावन्धे या पदवेन्मयि लोकनिरुपान्तावजनबन्धो शिवेन आदत्यता पश्यता विषमया धर्मवृन्दुर्भे सर्वागं रक्षणे वोमहिवच्च परमोजनधत्ता ओमानुदवर्जनः पवित्रेजरणे यद्गोदाजमनातमा पणन्दमादेव जनाः पणन्दमणमोधिया पणन्दविश्वायवः जातवेद पवित्रवदे पवित्रेण पुनाहिमा दुर्गेण देवतेज्जले अग्ने कृत्स्वागमपूर्ण यस्ते पवित्रमञ्जले अग्नेर्वन्दर ब्रह्मदेवनिमिः उभाभ्यां देवविदः पवित्रेण जपेण च इदं ब्रह्मपणिभिः वैश्वदेवी पुनदेव्याकारे यस्ते भक्ते सर्वो वेदवृत्ताः त्वयान्तमादेषु वैगस्यावदोरहीनां वैश्वरसब्रह्मणोदो पादप्रणोदमयोः यावावदेवेदावयोभिः प्रदावरेके वामनीता बृहद्भेदविधद्रभिः परजट्टेभेदभिः अग्ने रक्षै पुनाहिव येन देवावनता येनावो दिव्यङ्गदः तेन दिव्येन ब्रह्मणा इदं ब्रह्मपणिभिः यः पावमानेन चेदे तद्विद्ममृतमृतं सर्वबन्धुभूतमन्नादे उदितं वा दृशन पामानेर्योद्धेति तद्विद्ममृतमृतौ अस्मै धर्षदेः तिरकं धर्पिर्मधूदकम् आवाने स्वस्तेनेः सुदिदायमयस्तदेः यद्विद्ममृतोरडः ब्राह्मणे समनमिदम् आवाने सुदन्तनः सुवर्णमोदोहमम् आवान्दनदेन्दनः देवे देवे समाप्रदाः आवाने स्वस्तेनेः सुदिदाहि कृतः यद्विद्ममृतोरडः ब्राह्मणे समनमिदम् येन देवा पवित्रेण आत्मानं पुनर्देशदाः येन सहस्रधारेण आमान्यपुरुषमा राजापत्यं पवित्रं ततोऽस्यामहिरण्मयं येन ब्रह्मविदो वयं ब्रह्मम् इदं ब्रह्ममणिभिः ईश्वरीदेवदेव्याकाशे यस्ते भक्वे सर्वो विसृष्टाः वयान्तमादेशो वैकस्याम्योरहीनां तन्नोऽस्ति शिवदेः तस्य जुष्पदे ॐ शान्तिः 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 करुणाय नमः समस्तोपचारान् समर्पयामि तत्त्वायामि ब्रह्मणा बन्धमानः सदाशास्त्रे यजमानः अविर्भिः अहेडमानः वरुणेह बोधि पुरुषपुंसमानः आयुष्प्रमोधि भोर्भवस्कुलो अस्मात् कुम्भात् आवाहितं वरुणं यथास्थानं प्रतिष्ठापयामि शोभनार्थे क्षेमाय पुनरागमनाय च प्रज्ञामि प्रथमे अश्विनो भागभ्यां उष्णोत्तराभ्यां अनन्तस्ते वैरज्येन वीर्याय अन्नाध्याय प्रज्ञामि सर्वदा द्वेकवजानः निन्नस्ताद्वेवनादिव पूर्वं भविष्येनैवाज्यम् आवश्यन्धन्तु मेकतः भोर्भवस्तु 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 वः समस्तपापक्षयकरम् करुणदेवतापादोदकं
भव परशुद्धव हिरण्यं अश्रुतं भव ह्रीङ्कारेण अभिजिह्वामि अभवरणि अभवरणि गङ्गागङ्गात् सम्भवसि हृदयामे अभिजायते आत्मावि पुत्रनामासि सजीव शरदशतम् अस्मा भव परशुद्धम हिरण्यम् अश्रुतं भव ह्रीङ्कारेण अभिजिह्वामि अभवरणि गङ्गागङ्गात् सम्भवसि हृदयामे अभिजायते आत्मावि पुत्रनामासि सजीव शरदशतम् अस्मा भव परशुद्धम हिरण्यम् अश्रुतं भव ह्रीङ्कारेण अभिजिह्वामि अभवरणि वलது கால் ரைட் अभवरणि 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 குழந்தையோட உச்சம் தலையை மோந்து பாருங்க नाम्यसि नाम्ना त्वं लिखित नाम्यसि नाम्ना त्वं लिखित नाम्यसि लक्ष्य नाम्ना त्वं लक्षत नाम्यसि नाम्ना त्वं लक्षत नाम्यसि नाम्ना लक्षत नाम्यसि रखा है बच्चे का लक्ष्य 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 नहीं लक्ष्य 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 यानी कि फोकस लक्ष्य आमच्याकडे पण लक्ष दे त्यांच्या लिखित लिखित எழுது நேர்களை போய் நான் படிச்சு ऑन रेकॉर्ड लक्ष्य लक्ष्य ओके रेकॉर्ड नेम लक्ष्य கூப்பிடுங்க பேர் கூப்பிடுங்க लक्ष्य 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 தாத்தா कमी पण या टाकूया हो हो काय करते आले बस हो गया लक्ष्य होते नहीं जा पा रहा मैं स्वाहा शुभ स्वाहा इति भवन्तः महान्तः अनग्रन्थन् शुभमुहूर्तोऽस्तु
सुप्रतिष्ठितमस्तु महिरना योवश्यपथमोरथस्य भायनेहनः उषतीरिवमातरः तस्मा अरङ्गमावयसक्रियन्वदा आपो जनयदा जनः नक्षत्राणि शांति पुरुषांति ब्रह्मणांति ब्राह्मणांति शांति शांति तया शांति ओम शांति शांति शांति
जातकर्म नामकरणे मुहूर्तस्तु मुहूर्तोऽस्तु विबन्धो महान्तो न ग्रन्थन्तो शुभमुहूर्तोऽस्तु प्रतिष्ठितम् कर्मणः
प्रदक्षिणाकानि शताङ्गूलानि नानाभूतेभ्यः नानाधर्मभ्यः ब्राह्मणेभ्यः तेभ्यः मध्यमनं सम्प्रददे। தாய்மை வாழ்கென தூய செந்தமிழ்
बुट्टे घालायचे असतात